संस्कृत ईपीजी पाठशालायां भवतां भवतीनां च स्वागतं विधीयते। हरे राम त्रिपाठी नामाहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य सर्वदर्शन विभागस्य आचार्यः अध्यक्षः अस्मि। तस्मिन् विभागे सर्वदर्शनम् अध्यापयामि। व्याख्यानेऽस्मिन् पातञ्जलयोगसूत्रमधिकृत्य व्याख्यानं भविष्यति। तत्रापि व्यासभाष्यसहितं पातञ्जलयोगसूत्रमेव प्रतिपाद्य विषयो भविष्यति। यद्यपि पातञ्जलयोगसूत्रं चतुर्षु पादेषु विभक्तो वर्तते, तत्र विभूति कैवल्य पादौ आश्रित्य इदानीं व्याख्यानं मया विधीयते। अनयोः पादयोः ये मुख्याः सिद्धान्ताः सन्ति, तेषु अन्यतमाः सन्ति विभूतयः सिद्धयश्च। तत्रापि विभूति सिद्धयोः मध्ये ये उपशीर्षकाः सन्ति ते च इत्थं सन्ति। संयमः, असंप्रज्ञात समाधेः बहिरंगानि, निरोध परिणामः, समाधि परिणामः, एकाग्रता परिणामः, अतीतानागत ज्ञानम, सर्वभूतरुत ज्ञानम, पूर्वजाति ज्ञानम, परचित्त ज्ञानम, अंतर्धानम, हस्तिबलादीनि, भुवन ज्ञानम, नक्षत्र ज्ञानम, सिद्ध दर्शनम, अन्ये विभूतयः सिद्धयः, कैवल्य प्रागभारम चित्तम, धर्ममेघ समाधि, कैवल्यम चेति मुख्याः विषयाः सन्ति। संप्रज्ञात समाधेः वा असंप्रज्ञात समाधेः साक्षात् वा परंपरया साधनं संयमः भवति। संयमस्तु धारणाध्यान समाधीनाम् एकत्र नियमनम् इति। योगिनः विभूतिं प्राप्य योगस्य प्रतिकूल विभूतिः परित्यज्य तदनुकूल विभूतिः सिद्धिश्च संप्राप्य योगं प्राप्नुवन्ति। अतएव पाठेऽस्मिन् लोके काः काश्च विभूतयः भवन्ति, काः काश्च सिद्धयः भवन्ति, तेषां किं स्वरूपम् इति जिज्ञासायां विभूतीनां सिद्धीनां च स्वरूपं यथाशास्त्रं निरूपयामि। असंप्रज्ञात समाधौ कानि बहिरंग साधनानि भवन्ति इत्यपि प्रतिपादयिष्यामि। तदनन्तरं धर्ममेघ समाधेः कैवल्यस्य च स्वरूपं निरूपितं भविष्यति। संयमः नाभिचक्रे, हृदय पुंडरीके, नासिकाग्रे वा बाह्ये विषये चित्तस्य वृत्तिमात्रेण बन्धः धारणा। तस्मिन् देशे ध्येयावलम्बनस्य प्रत्ययस्य एकतानता सदृशः प्रवाहः ध्यानम्। तदेव अर्थमात्र निर्भासं स्वरूपशून्यमिव समाधिः। एकस्मिन् ध्येय विषये धारणा ध्यान समाधयः यदि भवन्ति तदा संयम शब्देन उच्यते। सूत्रकारोऽपि वदति त्रयमेकत्र संयमः। धारणा ध्यानं समाधिश्चेत्यस्य फलम् अतीतानागत पदार्थानां ज्ञानं वर्तते। त्रयाणां तांत्रिकी परिभाषा संयमो भवति। सूत्रे एकत्र शब्दस्य अर्थः एक विषयकमिति, तथा च धारणाध्यान समाधयः इति त्रयमपि एक विषयकं सत् संयम इत्युच्यते। तेषां समुदायस्य संयम संज्ञा भवति। संयमस्य दृढीकरणात् विवेकख्यातेः वैशारद्यं भवति। संयमस्य भूमिषु स्थूल सूक्ष्मावलंबन भेदेन व्यवस्थितासु चित्तवृत्तिषु विनियोगः कर्तव्यः।
अधराम अधराम चित्तभूमिं जित्वा ताम ताम च ज्ञात्वा उतरस्यां भूमौ संयमो विधेयः। असंप्रज्ञात समाधेः बहिरंगानि यम नियमासन प्राणायाम प्रत्याहाराख्यानि योगांगानि संप्रज्ञात समाधेः बहिरंगानि भवन्ति। धारणा ध्यान समाधयस्तु अंतरंगानि यतो हि साक्षात् समाधि स्वरूप संपादकत्वात्। धारणा ध्यान समाधिनामपि संप्रज्ञात समाधिं प्रति बहिरंगत्वं सिद्धं भवति। यतो हि संयमः यथा संप्रज्ञात समाधेः साक्षात् कारणं भवति तथा असंप्रज्ञात समाधिं प्रति परंपरया कारणं भवति। निरोध परिणामः पंचचित्तभूमिषु क्षिप्तं मूढ़ं विक्षिप्तं च चित्तभूमिः यथा व्युत्थान शब्देनोच्यते तथैव एकाग्रभूमिरपि। असंप्रज्ञात समाध्यपेक्षया व्युत्थानं भूमिरिति पंचमी चित्तभूमिः निरोधः इति। तस्मिन् काले प्रकृष्टसत्त्वस्य असंगितया चेतसः परिणामः। ताभ्यां व्युत्थान निरोधाभ्यां जनितौ यौ संस्कारौ तयोः व्युत्थानस्य अभिभवः निरोधस्य प्रादुर्भावश्चेति यदा भवतः तदा निरोधक्षणे चित्तस्यान्वयो भवति स निरोध परिणामः। अभिभव शब्दस्य अर्थो भवति तनुभावतया कार्यकारणा सामर्थ्येन अवस्थानम्। प्रादुर्भावस्तु वर्तमानावस्थायाम् अभिव्यक्तिरूपतया आविर्भावः। तथा च व्युत्थानचित्तस्य संस्काराः यदा तिरोभवन्ति अथ च निरोधचित्तस्थ संस्काराः आविर्भवन्ति तदा निरोध परिणाम शब्देनोच्यते। समाधि परिणामः चित्तस्य विक्षिप्ततायाः तिरोभावः एकमात्र विषयतायाः आविर्भावः यदा भवति तदा समाधि परिणाम शब्देन उच्यते। व्यासेन उच्यते सर्वार्थता चित्तधर्मः एकाग्रतापि चित्तधर्मः। सर्वार्थतायाः क्षयरर्थात् तिरोभावः एकाग्रतायाः उदयः आविर्भावः इति। तयोर्धर्मित्वेन अनुगतं चित्तं तदिदं चित्तम् अपायोपजनयोः स्वात्मभूतयोर्धर्मयोरनुगतं समाधीयते। सचित्तस्य समाधि परिणामः। अतएव सूत्रकारो वदति सर्वार्थतैकाग्रतयोः क्षयोदयौ चित्तस्य समाधि परिणामः। अर्थात क्षिप्त मूढ़ विक्षिप्तात्मक भूमीनां क्षयो भवति अथ च एकाग्रता चित्तस्य उदयो भवति तदा चित्तस्य समाधि परिणामः भवति। एकाग्रता परिणामः क्षिप्त मूढ़ विक्षिप्तायाः निशेष रूपेण क्षयानन्तरं पूर्व प्रत्ययस्य विनाशः उत्तर प्रत्ययस्य उदयो यदा भवति तदा समाहित चित्तम् उभयोरनुगतम् एकाग्रता परिणामः इति महर्षिणा पतंजलिना निरूपितं। ततः पुनः शांतोदितौ तुल्य प्रत्ययौ चित्तस्य एकाग्रता परिणामः। अर्थात समाधौ आरूढ़स्य चित्तस्य पूर्ववृत्तिः उदयानन्तरं शांता भवति। पश्चात् तत् सदृशः एव उत्तर प्रत्ययस्योदयो भवति। समाधौ आरूढ़ः चित्तस्वरूपो धर्मी पुनः तथैव एकाग्रता संतान रूपं यत् चोभयोः अनुगतमिति। अर्थात निरोध परिणामकालिकं चित्तं व्युत्थान संस्कार निरोध संस्काराभ्याम अनिर्वतम्। अर्थात निरोध परिणामकालिकं चित्तं व्युत्थान संस्कार निरोध संस्काराभ्याम अनिवृत्तं भवति। एवं एकाग्रता परिणामकालिकं चित्तमपि शांतोदिताभ्यां वृत्तिभ्यां सह अन्वितो भवति। तस्य चित्तस्य तात्कालिक परिणामो वर्तते अतीतानागतादि ज्ञानम्। धर्मलक्षणावस्था परिणामेषु संयमात् अतीत पदार्थ विषयक ज्ञानम् अनागत पदार्थ विषयक ज्ञानञ्च जायते। अर्थात निरोध परिणाम समाधि परिणाम एकाग्रता
परिणाम विषयक धारणा ध्यान समाधिनां संपादितत्वात् योगिनः भूत भविष्य वर्तमान कालिकानां सर्वेषां पदार्थानां साक्षात्कारं कुर्वन्ति। परिणामत्रयम् आश्रित्य अतीतानागत पदार्थानां साक्षात्कारस्तु योगमाध्यमेनैव भवति। तथा च सूत्रकारः आह परिणामत्रय संयमात् अतीतानागत ज्ञानम् इति सर्वभूतरुत ज्ञानम् श्रोत्रेन्द्रियजन्यत्वे सति प्रत्यक्ष विषयत्वं शब्दस्य लक्षणं यद्वा नियतक्रम वर्णात्मकत्वे सति नियतैकार्थ प्रतिपत्त्यवच्छिन्नत्वे सति श्रोत्रेन्द्रियजन्य प्रत्यक्ष विषयत्वं शब्दस्य लक्षणं यथा घटः इति शब्दः पदजन्य प्रतीति विषयत्वम् अर्थस्य लक्षणं यथा कम्बुग्रीवादिमत्वरूपो घटः इति विषयाकारा बुद्धिवृत्तिर्ज्ञानं घटः इति प्रत्ययः। ते एते भिन्नाः सन्ति यतो हि गुणपदार्थस्य वाचकः शब्दः द्रव्यपदार्थो वाच्य विषय विशेषः अर्थः प्रत्ययः गुणपदार्थो विषयी एतेषां परस्परं तादात्म्यं न भवति। अतएव एते भिन्नाः सन्ति। इतरेतराध्यासात् शब्दार्थज्ञानानां व्यवहारे परस्परं संकीर्णत्वं भवति। कश्चन अन्यं प्रति गाम् आनय इति वदति तं श्रुत्वा कश्चन श्रोता गोस्वरूपम् अर्थं गुत्वावच्छिन्नं शासनादिमत्पिण्डं शब्दं च तद्वाचकं ज्ञानं च तद्ग्राहकम् अभेदेनैव विनिश्चिनोति। कश्चन यदि पृच्छति कोऽयमर्थः कोऽयं शब्दः किमिदं ज्ञानं तदा संकीर्णमेवोत्तरं ददाति। गोरिति शब्दः गोरित्यर्थः गोरिति ज्ञानम् अतः त्रयाणाम् एकतत्वतया अध्यवसायः शङ्करः इति। तथा च शब्देऽर्थे तयोः ज्ञाने च संयमात् सर्वभूतरुतज्ञानं भवति। पूर्वजातिज्ञानं संयमेन संस्कारस्य साक्षात्कारात् पूर्वजातेः ज्ञानं भवति। स्मृतिक्लेशहेतवः वासनारूपाः संस्काराः विपाकस्य हेतवः धर्माधर्मरूपाश्च भवन्ति। पूर्वजन्मनि अभिसंस्कृताः परिणामचेष्टा निरोधशक्ति जीवनधर्मवद परिदृष्टाश्चित्तधर्माः तेषु संयमः संस्कार साक्षात्कार क्रियायै समर्थः तेषामपि साक्षात्करणम्। तस्मात् साक्षात्कारात् पूर्वजातिज्ञानं योगिनः उत्पद्यन्ते। परत्रापि अयमेव संस्कार साक्षात्करणात् परजाति संवेदनं भवति। यथा भगवतः यज्ञिसव्यस्य संस्कार साक्षात्करणात् दशसु महासर्गेषु जन्म परिणाम क्रमम् अनुपश्यतः विवेकजं ज्ञानं प्रादुरभवत्। परचित्तज्ञानं प्रथममुखरागादिलिङ्गेन परोक्षतया ज्ञान परचित्त विषयक संयमात् रागादिसहितस्य वा रागादिरहितस्य परचित्तस्य साक्षात्करणात् परचित्तस्य ज्ञानं भवति। अतएव पतंजलिना उक्तं प्रत्ययस्य परचित्तज्ञानं। योगवार्तिककारः अपि वदति रागादिमत्याः स्वकीयचित्तवृत्तेः संयमेन आशयादिरूपैः अशेषविशेषैः साक्षात्करणात् ततः तस्मात् चित्तात् परस्य भिन्नस्य चित्तान्तरस्यापि अशेषविशेषतः ज्ञानं संकल्पमात्रेणैव भवति। अत्र कृष्णवल्लभाचार्योऽपि कथयति परचित्तस्य संयमेन साक्षात्करणात् विविधविषयकं परचित्तं योगी जानाति। परमनोरथान् ज्ञात्वा अंतर्यामी पदवाच्यः योगी भवति। अंतर्धानम् अस्माकं शरीरं पंचभूतात्मकं विद्यते तच्च रूपवत्तया चाक्षुषो भवति। रूपेण हि कायस्य तद्रूपं च रूपेण हि कायश्च तद्रूपं च चक्षुर्ग्रहण कर्म शक्तिम् अनुभवति। तत्र यदा रूपे योगिभिः संयम विशेषो क्रियते तदा रूपस्य ग्राह्य शक्ति रूपवत् काय प्रत्यक्षता हेतु स्तंभ्यते।
तदनन्तरं ग्राह्यशक्तिस्तम्भे सति योगी अंतर्धानं भवति। तथा च रूपरसगन्धस्पर्शशब्दसंयमात् तद्ग्राह्यशक्तिस्तम्भे चक्षुस्त्व रसत्व गंधत्व स्पर्शत्व शब्दत्व प्रकाशासंप्रयोगे तदंतर्धानम इति। अतएव सूत्रकारः आह काय रूप संयमात् तद्ग्राह्य शक्ति स्तंभे चक्षु प्रकाशासंप्रयोगे अंतर्धानम इति। अर्थात शरीरम शब्द स्पर्श रूप रस गंधात्मकं तच्च रूपवत्तया चक्षुरेन्द्रियजन्य प्रत्यक्ष विषयं भवति। अतो रूपे काचित् ग्राह्य शक्ति विद्यते। योगी यदा स्वकायस्य रूपे संयमं करोति तदा रूपनिष्ठा या ग्राह्य शक्ति सा स्तंभते। तेन योगी शरीरस्य रूपं तिरोभूतम् इव आवृत्तं भवति। अतः परेषां चक्षुष्प्रकाशस्य नेत्रवृत्तेः योगो न स्वशरीरे भवति। अर्थात स्वशरीर रूपं परस्य चक्षुर्विषयो न भवति। हस्तिबलादीनि पूर्वजन्मनि सत्कर्माणि असत्कर्माणि च जीवाः कुर्वन्ति। पूर्वकृतं यदायुविपाकं तत्कर्म तच्च द्विविधं भवति सोपक्रमं निरुपक्रमं च। उपक्रम शब्दस्यार्थः व्यापारः तेन सहितं सोपक्रमं तीव्रवेगेन फलदं भवति। तीव्र व्यापाररहितं च निरुपक्रमं मन्दवेगेन फलप्रदं भवति। तथा च सोपक्रम कर्मणः संयमेन साक्षात्करणात् शीघ्र मरणस्य ज्ञानं भवति। निरुपकर्मणः संयमेन साक्षात्करणात् विलम्बेन मरणस्य ज्ञानं भवति। अतएव उक्तं सोपक्रमं निरुपक्रमं च कर्म तत्संयमात् अपरांत ज्ञानम् अरिष्टेभ्यो वा। आनंदितेषु भूतेषु मैत्री विषयक संयमं कुर्वन् योगी सुखिषु सर्वत्र मित्रतां लभते। दुखितेषु आनंदितेषु भूतेषु मैत्री विषयक संयमं कुर्वन् योगी सुखितेषु सर्वत्र मित्रतां लभते। दुखितेषु भूतेषु करुणा विषयक संयमं कुर्वन् योगी दुखित भूतेषु करुणाबलं लभते। पुण्यशीलेषु मुदिता विषयक संयमं कुर्वन् योगी पुण्यवस्तु मुदिताबलं लभते। एवं हस्तिबले संयमं कुर्वन् योगी हस्तिबलो भवति वैनितेयबलः भवति। वायुबले संयमं कुर्वन् वायुबलः भवति। यमबले संयमं कुर्वन् यमबलः भवति। विराजपुरुषबले संयमं कुर्वन् विराजबलः भवति। परमेश्वरे संयमं कुर्वन् परमेश्वरबलः भवति। अतएव सूत्रकारेण उक्तं बलेषु हस्तिबलादीनि इति। भुवनज्ञानं प्रवृत्तिः विषयवती ज्योतिष्मती च तयोः यः असौ आलोकः सात्विक प्रकाश प्रसरस्तस्य निखिलेषु विषयेषु न्यासात् तद्वाशितानां विषयाणां भावनात् सान्तःकरणेषु इंद्रियेषु प्रकृष्ट शक्तिमापन्नेषु सूक्ष्मस्य परमाण्वादेः व्यवहितस्य भूम्यन्तर्गतस्य निधानादेः विप्रकृष्टस्य मेर्व पर पार्श्ववर्तिनो रसायनादेः ज्ञानमुत्पद्यते। सूर्ये प्रकाशमये यः संयमं करोति तस्य सप्तसु भूर्भुवः स्वः प्रभृतिषु लोकेषु यानि भुवनानि तत्तत्सन्निवेश भाञ्जि पुराणि तेषु यथावद् अस्य ज्ञानमुत्पद्यते। अत्र कृष्णवल्लभाचार्यः वदति सूर्ये देवे संयमेन यत्र यत्र सूर्यकरा व्याप्नुवन्ति तत्तद्भुवनस्थानां यावतां पदार्थविशेषाणां ज्ञानं भवति। पृथ्वीलोकम् अन्तरिक्षलोकं स्वर्गलोकं च सूर्यरश्मि व्याप्तं भवति। प्रजापतिसंयमात् महर्लोकज्ञानं भवति। ब्रह्मणि संयमात् जनः तपः सत्यलोकानां ज्ञानं च जायते। बले संयमात् अतललोकस्य ज्ञानं। हरेः संयमात् वितललोकस्य ज्ञानं। बलि संयमात् सुतललोकस्य ज्ञानं। मये संयमात् तलातललोकस्य ज्ञानं। शेषे संयमात् महातल रसातल पाताल लोकानां ज्ञानं च भवति। विराट संयमात् आलोकाकाश ज्ञानं। शिव लिंग ज्योति संयमात् कैलास ज्ञानं च भवति। निराकार चिन्मयाकाशतः
10 गुणाधिकः पंचशतपरार्धयोजनायामः विद्यते विष्णुलोकः। तस्मिन् लोके दिव्यं लक्ष्मीजुष्टं विष्णोः शरीरं तिष्ठति। तस्य ज्ञानं सत्त्वस्वभावाकाशज्ञानं विष्णुसंयमात् भवति। नक्षत्रज्ञानं चन्द्रे संयमात् नक्षत्राणां विशिष्टसन्निवेशस्य ज्ञानं भवति। यद्यपि ताराविषयकं ज्ञानं सर्वे कुर्वन्ति तच्च ज्ञानं सामान्यज्ञानं भवति। यदा चन्द्रे संयमं करोति योगी तदा अमुक तारा अमुक स्थाने तिष्ठति इति ज्ञानं जायते। अतएव सूत्रकारेण उक्तं चन्द्रे ताराव्यूह ज्ञानं। चन्द्रे संयमं कृत्वा ताराणां व्यूहं विजानीयात्। ध्रुवे संयमात् ताराणां गतिज्ञानं जायते। ध्रुवे तद्गतिज्ञानं। नाभिचक्रे संयमं कृत्वा कायव्यूह विजानीयात्। अर्थात शरीरे स्थितानां वातादिदोषत्वकलोहितादिधातूनां समूहस्य ज्ञानं योगी प्राप्नोति। अत्र त्वग्लोहितमांसस्नायु अस्ति मज्जा शुक्राणि सप्तधातवः शरीरे भवन्ति। एतेषां ज्ञानं योगी प्राप्नोति। कण्ठकूपे क्षुत्पिपासा निवृत्तिः। जिह्वायाः अधोभागे तन्तुः विद्यते, ततः अधोभागे कण्ठो विद्यते, तस्य अधोभागे कूपोऽस्ति। तत्र संयमात् क्षुत्पिपासे न बाधेते। कूपात् अधोभागे हृदयप्रदेशे एका कूर्माकारा नाडी विद्यते। तत्र संयमात् एका योगिनः शरीरं चित्तञ्च स्थिरतां प्राप्नुतः। सिद्धदर्शनं शिरः कपाले अन्तश्छिद्रं भास्वरं ज्योतिः वर्तते। तत्र संयमं योगी करोति। ततः पृथिव्याकाशयोः मध्ये ये सिद्धाः विचरणं कुर्वन्ति वा तिष्ठन्ति तेषां दर्शनं भवति। पतञ्जलिना उक्तं मूर्ध्वज्योतिषी सिद्धदर्शनं। भाष्यकारस्य कथनं वर्तते यत् मूर्धज्योतिषी संयमं कृत्वा सिद्धानां द्यावापृथिव्योरन्तरालचारिणां दर्शनं भवति। तत्र टीकाकाराः वदन्ति मस्तकस्य कपालप्रदेशस्य मध्ये एकः छिद्रो वर्तते भास्वरज्योतिस्वरूपः। यतो सुषुम्ना नाडी द्वारा सात्विकचित्तप्रकाशेन प्रकाशितो वर्तते। तस्मिन् संयमेन आकाशपृथिव्योः मध्ये ये सिद्धाः विचरन्ति तेषां दर्शनं भवति। अन्ये विभूतयः प्रतिभाऊहः प्रतिभायाः अर्थः तर्कना अपि भवति। तद्विषयकसंयमेन यज् ज्ञानमुत्पद्यते तच्च ज्ञानं प्रातिभज्ञानमिति। प्रातिभसंयमात् योगी भूत भविष्य वर्तमानकालेषु विद्यमानानां पदार्थानां ज्ञानं करोति। शरीरे यस्मिन् आत्मा तिष्ठति स च आत्मा हृदये हृदयस्य अन्तः चित्तमस्ति। आत्मशरीरहृदयचित्तानां परस्परसम्बन्धो वर्तते। अतः हृदये संयमात् चित्तस्य साक्षात्कारं योगी करोति। ततः चित्तसमन्वित भवति। अर्थात योगी सवृत्तिविशिष्टचित्तस्य परवृत्तिविशिष्टचित्तस्य साक्षात्कारं करोति। अतएव पतञ्जलिना उक्तं हृदयश्चित्तसमन्वित इति। मूलप्रकृतेः सत्त्वप्रधानपरिणामः प्रकाश सुखात्मिका बुद्धिः सत्त्वपदवाच्या भवति। चेतनः आत्मा पुरुषः। बुद्धिः जडात्मिका अस्ति। तत्र जडत्वधर्मः तिष्ठति। पुरुषः चेतनः तत्र चेतनत्वधर्मः तिष्ठति। जडत्वचेतनत्वविरुद्धौ धर्मौ स्तः। तथापि अत्यन्तासंकीर्णयोः धर्मयोः अविवेकात् ऐक्यज्ञानं भवति। ऐक्यज्ञानमेव भोगः। स च भोगप्रत्ययः सत्त्वस्य पदार्थत्वात् दृश्यः। यस्तु तस्माद् विशिष्टश्चित्तिमात्ररूपोऽन्यः पौरुषेयः प्रत्ययः तत्र संयमात् पुरुषविषया प्रज्ञा जायते। पुरुष एव तं प्रत्ययं स्वात्मावलम्बनं पश्यति। पुरुषविषया या प्रज्ञा भवति सा च प्रज्ञा प्रकृतिपुरुषयोः विवेकज्ञानमिति। बुद्धिवृत्तेः विषयः पुरुषः नास्ति। अतएव श्रुतौ उक्तं विज्ञातारम् अरेकेन बीजानीयात्। प्रकृतिपुरुषयोः विवेकज्ञानविषये पतञ्जलिना उक्तं सत्त्वपुरुषयोः अत्यन्तासंकीर्णयोः प्रत्ययाविशेषो भोगः पदार्थात् स्वार्थसंयमात् पुरुषज्ञानम् इति। प्रातिभज्ञानात् सूक्ष्मव्यवहितविप्रकृष्टातीतानागतज्ञानं भवति।
प्रातिभात श्रोत्रेण इंद्रियेण दिव्य शब्द श्रवणं भवति। पुरुष ज्ञानानन्तरं त्वगिन्द्रियेण दिव्य स्पर्शो भवति। अथ च रसनेन्द्रियेण दिव्य रसस्य ज्ञानं, घ्राणेन्द्रियेण गन्धस्य ज्ञानं च भवति। अतएव पतंजलिना उक्तम् ततः प्रातिभ श्रावण वेदना दर्शा स्वाद वार्ता जायन्ते इति सिद्धयः। प्रातिभादयः सिद्धयः समाहित चित्तस्य उत्पद्यमानाः समाधिषु विघ्न स्वरूपाः एव भवन्ति। अतएव उपसर्ग पदवाच्याः इति। यतो हि पुरुष साक्षात्कारजनक समाधेः विरोधिन्यः भवन्ति। एताः प्रतिभादयः व्युत्थानावस्था कालां योगिनां सिद्धयः भवन्ति। पतंजलिना उक्तं ते समाधौ उपसर्गा व्युत्थाने सिद्धयः इति। जन्मकालादेव दरिद्रः पुरुषः एव स्वल्पधन लाभात् स्वात्मानं धनवान् अस्मि इति मत्वा कृतार्थं स्वीकरोति। तथैव व्युत्थित चित्त पुरुषः पुरुष दर्शनापेक्षया पूर्वोक्त सिद्धिः संप्राप्य सोत्कर्षं मत्वा कृतार्थं स्वीकरोति। परंतु समाहित चित्त योगी पूर्वोक्त सिद्धि आत्म साक्षात्कारस्य जनके असंप्रज्ञात समाधौ अंतरायं मन्यते। लोभीभूतस्य मनसः अप्रतिष्ठस्य शरीरे कर्माशयवशात् वन्धः प्रतिष्ठा। वन्धे यानि कारणानि भवन्ति तेषां शैथिल्यात् समाधियस्य प्रचार संवेदनात् च योगी चित्तं स्वशरीरान्निष्कृष्य शरीरान्तरेषु निक्षिपति। यदा शरीरान्तरेषु चित्तं निक्षिप्तं भवति इन्द्रियाण्यपि शैथिल्यात् परशरीरेषु निक्षिपन्ति। अत्र भाष्यकारः उदाहरणं ददाति। मक्षिकाः मधुकरजराजानम् उत्पतन्तम् अनुत्पतन्ति, निविशमानम् अनुनिविशन्ते, तथैव इन्द्रियाण्यपि परशरीरावेशे चित्तम् अनुविधीयन्ते। अतएव पतंजलिना उक्तं बन्धकारणे शैथिल्यात् प्रचार संवेदनाच्च चित्तस्य परशरीरावेशः। संयमद्वारा उदानवायुजयात् जलेषु पंकेषु कंठकेषु च सुखपूर्वके गच्छति योगी। अथ च प्रयाणकाले उत्तरायण मार्गेण ऊर्ध्वगमनं करोति। संयमजन्य समाख्यः प्राणजयात् ज्वलनं भवति। योगिनः शरीरे श्रोत्राकाशयोः संबंध संयमात् दिव्यं श्रोत्रं भवति। कायाकाशयोः संबंध विषयक संयमात् लघुतुल संयम द्वारा चित्तस्य समापत्तिश्च योगी आकाशगमनं करोति। अत्र भाष्यकारोऽपि वदति यत्र कायस्तत्राकाशं तस्यावकाशदानात् कायस्य तेन संबंध प्राप्तिः तत्र कृत संयमो जित्वा तत्संबंधं लघुषु वा तूलादिषु आपरमाणु समापत्तिं लब्ध्वा जित संबंधो लघुर्भवति। लघुत्वात् जले पादाभ्यां विहरति। ततस्तूर्णनाभि तंतुमात्रे विहृत्य रश्मिषु विहरति। ततः यथेष्टम् आकाशगतिरस्य भवति। पंचमहाभूतजयात् अर्थात् भूतानां स्वभावः योगिनः संकल्पानुसारं यदा भवति तदा अणिमादिसिद्धीनां प्रादुर्भावो भवति। पतंजलिना उक्तं ततो अणिमादि प्रादुर्भावः काय संपद धर्मानभिघातश्च अर्थात पंचभूत स्वरूपाणि जित्वा भूत जयो भवति। तज्जयात् वस्सानुसारिण्य एव गावोस्य संकल्पानुविधायिन्यः भूत प्रकृतयो भवन्ति। तस्मात् अणिमा योगी अणुर्भवति लघुर्भवति तदा लघिमा सिद्धिर प्रादुर्भावो भवति। महिमा महान भवति। प्राप्ति अंगुल्यग्रेण अपि चंद्रमसं स्पृशति। प्राकाम्यम इच्छा नभिघातः भूमौ उन्मज्जति यथोदके निमज्जति। भूत भौतिकेषु वशी भवति वशित्व सिद्धि। यदा योगी ईशित्वं प्राप्नोति तदा ईश्वरवत् मूल प्रकृतिं स्ववशं कृत्वा जगतः उत्पत्तौ स्थितौ लये च समर्थो भवति। यदा योगिनः पार्श्वे सत्य संकल्पता आयाति तदा कामावसायित्वं प्राप्नोति। रूपलावण्य बल वज्र संहननत्वानि काय संपत् मंत्रैः आकाशगमनादि लाभः तपसा संकल्प सिद्धिर्भवति। देहांतरिता जन्मना सिद्धि औषधिभिः असुर भवनेषु रसायनेन
काय वज्रसारत्वस्य सिद्धिर्जायते कैवल्य प्रागभारम चित्तम विशेषदर्शिनः विवेकिनः पुरुषस्य चित्तस्य अवस्थां दर्शयति सूत्रकारः। तदा विवेकनिम्नं कैवल्यं प्रागभारम चित्तम अर्थात विवेक ज्ञानोदय काले चित्त समाहितं भवति। विवेक ज्ञानात् पूर्वं योगिनः चित्तं विषयाभिमुखं बहिर्मुखञ्च अज्ञानस्येव संचरणशीलञ्च आसीत्। विवेक ज्ञानानन्तरं कैवल्यपर्यन्तं चित्तं विश्रान्तिमत् विवेक ज्ञान मार्गे संचरणशीलञ्च भवति। यथा दग्धबीजमङ्कुरणे असमर्थं भवति तथैव पंचक्लेशाः दग्धबीजभावः पूर्वसंस्कारो न प्रत्यय प्रसुर्भवति। धर्ममेघस्समाधिः कस्यापि जनस्य ऋणं दत्त्वा तेन प्रतिमासं शुल्कं स्वीक्रियते तस्यापरं नाम कुसीद इति। कुसीदस्य लिप्सा यस्य पार्श्वे अस्ति स च कुसीदः। विवेकख्यात्या योगी सिद्धिः प्राप्नोति। सिद्धिविषयिका लिप्सा यस्य योगिनः पार्श्वे वर्तते स च योगी कुसीदः। तस्य धर्ममेघसमाधेः प्राप्तिः न भवति। धर्ममेघसमाधिं यः योगी इच्छति स च सर्वज्ञत्वादि सिद्धि प्राप्तावपि परवैराग्येन अकुसीदो भवति। परवैराग्येन विवेकख्याति लाभानन्तरं तद्वारा व्युत्थान संस्कारस्य क्षये सति प्रत्यांतरोत्पत्तेः अभावे सति स च योगी धर्ममेघसमाधिं प्राप्नोति। अत्र पतंजलिना उक्तं प्रसंख्यानेप्यकुसीदस्य सर्वथा विवेकख्याते धर्ममेघः समाधिः। भाष्यकारस्तु यदा अयं ब्राह्मणः प्रसंख्याने अपि अकुसीदः ततोपि न किंचित प्रार्थयते तथापि विरक्तस्य सर्वथा विवेकख्यातिरेव भवति इति संस्कारबीजक्षयात् नास्य प्रत्ययान्तराणि उत्पद्यन्ते तदा अस्य धर्ममेघो नाम समाधिर्भवति। धर्ममेघसमाधौ सति अविद्यादयः पंचक्लेशाः समूलकाशं कषिता भवन्ति। कैवल्यम् धर्ममेघसमाधेः प्राप्त्यनन्तरं पंचक्लेशानाम् अविद्यादीनां निवृत्तिर्भवति। धर्ममेघसमाधेः अनुष्ठानात् क्लेशकर्मादिक्षये सति योगी जीवनमुक्तो भवति। तदा चित्तनिष्ठसत्त्वगुणस्याच्छादकक्लेशकर्मादिरूपस्य सर्वावरणमलस्य रहितस्य चित्तस्य अपरिमेयात्मका परिच्छिन्नत्वात् ज्ञेयरूपबाह्यविषयोल्पः भवति। धर्ममेघसमाधेः प्राप्त्यनन्तरं पुरुषाय भोगमोक्षसम्पादनं कृत्वा कृतप्रयोजना प्रकृतिः विनिवर्तते। तदनन्तरं कृतकार्यरूपा प्रकृतिः यदा भवति तदा पुरुषार्थशून्यगुणानां स्वकारणे प्रधाने लये सति कार्यकारणात्मकगुणानां व्युत्थानसमाधिनिरोधसंस्काराणां मनसि लये सति मनः अहङ्कारे अहङ्कारस्य बुद्धौ बुद्धेः मूलप्रकृतौ लये च सति पुरुषः स्वस्वरूपे तिष्ठति। तदा स्वरूपप्रतिष्ठा तस्य भवति। तदेव कैवल्यमिति। अतएव उच्यते पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वा चित्तिशक्तिरिति। विभूतिपादेपि उच्यते पतंजलिना महर्षिणा तद्वैराग्यादपि दोषबीजक्षये कैवल्यं विवेकख्यातिः तज्जन्यसिद्धिविषयकपरवैराग्याच्च परवैराग्यजन्यात् असंप्रज्ञातसमाधेः रागादिदोषाणां बीजस्य अविद्यायाः क्षये सति आत्यन्तिकदुःखनिवृत्तिस्वरूपं स्वरूपप्रतिष्ठां पुरुषः प्राप्नोति। तदेव कैवल्यमिति। विषयसंग्रहः धारणाध्यानसमाधीनां तांत्रिकी संज्ञा संयमो भवति। अस्य निरूपणं विधाय तदनन्तरं निरोधपरिणामः समाधिपरिणामः एकाग्रतापरिणामश्चेत्यादीनां निरूपणं कृत्वा विभूतीनाम् अतीतानागतज्ञानादीनां प्रतिपादनं मया विहितमिति। तदनन्तरं मुख्यानां सिद्धीनां स्वरूपं प्रतिपाद्य कैवल्यप्रागभारं चित्तं धर्ममेघसमाधिः कैवल्यञ्चित्यादीनां यथाशास्त्रं स्वरूपम् अतिविस्तृतरूपेण अत्र विहितमिति। पाठस्य अस्य अध्ययनेनैव विभूतिपादस्य कैवल्यपादस्य च संक्षिप्तस्वरूपं ज्ञातुं शक्यते इति विस्तरस्तु पातञ्जलव्यासभाष्ये भवद्भिः द्रष्टव्यमिति। सर्वेभ्यः धन्यवादं वितीर्य विरमामि। धन्यवादः।